यदा सृष्टं जगत्सर्वं तदा लोकपितामहं चतुर्वेदसमायुक्तं शश्वतं धर्ममादिशत् किं सत्कर्म किमध्यात्मं यदि विद्यातुमर्हति सर्वशास्त्रेषु ग्रन्थेषु प्रमाणं पारमं श्रुतिः आर्षग्रन्थेषु सर्वेषु प्रतिश्रुतिप्रामाणमेव च सर्वत्र सारमदध्यान्यकल्याणहेतवे शुष्कवादरता केचिन्नन्यदस्थितिवादिनः सर्वे ते विलयं यान्ति मिथ्याकलहकारिणः नास्ति का वेदनिन्दका पाखण्डावेददूषकः एते सर्वे विनश्यन्ति मिथ्याचारप्रवर्तकः यज्ञदानतपःकर्म सध्यायोनिरतो भवेत् एष एव हि श्रुयुक्तसत्यधर्मसनातनः यज्ञधर्मं चरामि दानधर्मं चरामि तपोधर्मं चरामि कर्मधर्मं चरामि स्वाध्यायधर्मं चरामि पुनरपि यज्ञधर्मं चरामि पुनरपि दानधर्मं चरामि पुनरपि तपोधर्मं चरामि पुनरपि कर्मधर्मं चरामि पुनरपि स्वाध्यायधर्मं चरामि पुनः पुनरपि यज्ञधर्मं चरामि पुनः पुनरपि दानधर्मं चरामि पुनः पुनरपि तपोधर्मं चरामि पुनः पुनरपि कर्मधर्मं चरामि पुनः पुनरपि स्वाध्यायधर्मं चरामि सत्यं शरणं गच्छामि सत्यं धर्मं शरणं गच्छामि सत्यं धर्मं संघं शरणं गच्छामि सत्यं शरणं गच्छामि सत्यं धर्मं शरणं गच्छामि सत्यं धर्मं संघं शरणं गच्छामि सत्यं शरणं गच्छामि सत्यं धर्मं शरणं गच्छामि सत्यं धर्मं संघं शरणं गच्छामि।